दुर्गा अष्टोत्तरशतनामावली ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्येत्रम्बके गौरी नारायणे नमोऽस्तु ते ॐ दुर्गाय नमः ॐ शिवाय नमः ॐ महालक्ष्म्ये नमः ॐ महागौर्ये नमः ॐ चण्डिकाय नमः ॐ सर्वज्ञाय नमः ॐ सर्वालोकेश्ये नमः ॐ सर्वकर्मफलप्रदाय नमः ॐ सर्वतीर्थमयाय नमः ॐ पुण्याय नमः ॐ देवयोनये नमः ॐ अयोनिजाय नमः ॐ भूमिजाय नमः ॐ निर्गुण्णाय नमः ॐ आधारशक्तये नमः ॐ अनीश्वर्ये नमः ॐ निर्गुणाय नमः ॐ हिरण्यकाय नमः ॐ सर्वगर्वविदमर्ये नमः ॐ सर्वलोकप्रियाय नमः ॐ वाणये नमः ॐ सर्वविद्यादिदेवताय नमः ॐ पार्वते नमः ॐ देवमात्रे नमः शीये नमः ॐ विन्ध्यवासिने नमः ॐ तेजवत्ते नमः ॐ महामात्रे नमः ॐ कोटिसूर्यसमप्रदाय नमः ॐ देवताय नमः ॐ हरिरुपाय नमः ॐ सतेजसे नमः ॐ वर्णरुपिणे नमः ॐ गुणाक्षराय नमः ॐ गुणमत्याय नमः ॐ गुणत्रयविवर्जिताय नमः ॐ कर्मज्ञानप्रदाय नमः ॐ कान्ताय नमः ॐ सर्वसहारकारिणे नमः ॐ धर्मज्ञानाय नमः ॐ धर्मनिष्ठाय नमः ॐ सर्वकर्मविवर्जिताय नमः ॐ कामाक्षये नमः ॐ कामसहन्त्रे नमः ॐ कामक्रोधविवर्जिताय नमः ॐ शाङ्करये नमः ॐ शाम्भवे नमः ॐ शान्ताय नमः ॐ चन्द्रसूर्यविग्रलोचनाय नमः ॐ सूजयाय नमः ॐ जयाय नमः ॐ भूमिष्ठाय नमः ॐ जाह्नवे नमः ॐ जनपूजिताय नमः ॐ साश्राय नमः ॐ सामयाय नमः ॐ नित्याय नमः ॐ शुभाय नमः ॐ चन्द्राधर्ममस्तकाय नमः ॐ भारतये नमः ॐ भ्रामर्ये नमः ॐ कल्पाय नमः ॐ कराल्ये नमः ॐ कृष्णपिङ्गलाय नमः ॐ ब्राह्म्ये नमः ॐ नारायणये नमः ॐ रोद्रये नमः ॐ चन्द्रामृतपरिरुताय नमः ॐ ज्येष्ठाये नमः ॐ इन्दिराय नमः ॐ महामायाये नमः ॐ जगत्सृष्ट्याधिकारिणे नमः ॐ ब्रह्माण्डकोटिसंस्थानाय नमः ॐ कामिनये नमः ॐ कमलाय नमः ॐ काञ्चायने नमः ॐ कलालिताय नमः ॐ कालसहारकारिणे नमः ॐ योगनिष्ठाय नमः ॐ योगिगम्याय नमः ॐ योगधेयाये नमः ॐ तपस्विनीये नमः ॐ ज्ञानरूपाय नमः ॐ निराकाराय नमः ॐ भक्ताभीष्टबलप्रदाय नमः ॐ भूतात्मिकाय नमः ॐ भूतमात्रे नमः ॐ भूतशे नमः ॐ भूतधारिण्ये नमः ॐ स्वधारनारिमञ्जगताय नमः ॐ षडाधारिणे वर्धिने नमः ॐ मोहिताय नमः ॐ अशुम्भवाय नमः ॐ शुभ्राय नमः ॐ सुष्मायै नमः ॐ मात्राये नमः ॐ निरालसयाय नमः ॐ ॐमगन्त्राय नमः ॐ नीलसङ्गकाशाय नमः ॐ नित्यानन्दिने नमः ॐ हराय नमः ॐ पराय नमः ॐ सर्वज्ञानप्रदाय नमः ॐ अनन्ताय नमः ॐ सत्यायै नमः ॐ दुर्लभरूपिणे नमः ॐ सरस्वतये नमः ॐ सर्वगताय नमः ॐ सर्वाभीष्टप्रदायिनिये नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्य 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 नमो नमः इति दुर्गा समाप्तम्